ಸಂಸ್ಕೃತ ಭಾಷಾ ಭಗವದ್ಗೀತಾ ಭಾಷಾ. ಶ್ರೀಕೃಷ್ಣಃ ಗೀತೋಪದೇಶಂ ಸಂಸ್ಕೃತ ಭಾಷಾಯಾಂ ಕೃತವಾನ್. ಅತಃ ಗೀತಾ ಭಾಷಾಯಾಂ ಸಂಸ್ಕೃತ ಭಾಷಾಯಾಂ ಪಂಚನಿಮೇಷಪರ್ಯಂತಂ ವಯಂ ವಾಕ್ಯಂ ವದಾಮಃ. अस्मिन् दिवसे अस्माकं सर्वेषां कृष्णभक्तानां महान् सन्तोषः सञ्जातः. अस्माकं प्रधानमन्त्री श्री नरेन्द्र मोदी महोदयः लक्षकण्ठगीता पठन सन्दर्भे आगताः. नरेन्द्र मोदी महोदयः अर्जुन इव, अर्जुनः इन्द्रावतारः. श्रीमध्वाचार्याः वदन्ति अर्जुने नरावेशः वर्तते. अतः नरेन्द्र शब्दस्य अर्थः साक्षात् अर्जुनः. यत्र गीता प्रचलति तत्र अर्जुनः आगतः. अतः अर्जुन आगमनेन अस्माकं लक्षकण्ठगीता समर्पणं सम्पूर्णम् इति वयं भावयामः. नरेन्द्र मोदी महोदयः 14 वर्षानन्तरम् अत्र आगताः. तन्मध्ये राममन्दिरनिर्माणं कृत्वा आगताः. यथा श्रीरामः 14 वर्षानन्तरम् अयोध्यां प्रति आगतवान्, तद्वत् 14 वर्षानन्तरम् अस्माकं नरेन्द्र महोदयः अत्र श्रीरामराज्यस्थापनार्थम् आगताः. गत पुत्तिगमठ पर्याय समये 14 वर्षात् पूर्वं नरेन्द्र मोदी महोदयाः आगताः. तदनन्तरं द्वितीयवारं पुनः पुत्तिगमठ पर्याय समये एव आगताः. कारणं पुत्तिगमठ पर्यायः इन्द्रपर्यायः. अष्टमठेषु इन्द्रनाम केवलं पुत्तिगमठस्य. अतः अहं सुगुणेन्द्रः, सुश्रीन्द्रः, उपेन्द्रः इति इन्द्रपरम्परा पर्यायः. तदर्थं नरेन्द्र मोदी महोदयाः आगताः पुत्तिगमठीय पर्याय इति कारणेन.